सुन्दरं सितैकदन्तबन्धुरं गृमितपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवेतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रेदेन्द्रुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विरञ्चि विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलम् मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवं प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् मिनिमादरेण वक्रतुण्डनायकम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभात सूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्न हे मनुपुरप्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणं विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनै महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलम् मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवं प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानव प्रचण्डमुक्तिदायकं वक्रतुण्डनायकम् वक्रतुण्डनायकं नमामिनिचमादरेण वक्रतुण्डनायकम् वर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्न हे मनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्दुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विरञ्चि विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलं मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवम् प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि निचमादरेण वक्रतुण्डनायकं नमामि निच्यमादरेण वक्रतुण्डनायकम् वर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवेतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्न हेमनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्द्रुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विरञ्चि विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलं मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवम् प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि निच्यमादरेण वक्रतुण्डनायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् वर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवेतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्द्रुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणं विरञ्चि विष्णुवन्दितं विरूपलोचनं शुभम् గిరీశదర్శనేచ్చయ సమర్పితం పరాంబయా నిరంతరం సురాై భజామి తుందిలం భుందిలం మదౌలనచలా మంజుగుంజిరవం प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानव प्रचण्डमुक्तिदायकं वक्रतुण्डनायकम् वक्रतुण्डनायकं नमामिनिचमादरेण वक्रतुण्डनायकम् वर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहेमनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्द्रुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विरञ्चिविष्णुवन्दितं विरूपलोचनं शुभम् गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलं मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवं प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानव प्रचण्डमुक्तिदायकं नमामि निच्यमादरेण वक्रतुण्डनायकम् नमामि नमामिनिचमादरेण वक्रतुण्डनायकम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्नहे मनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रेदेन्दुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलम् मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवं प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि निचमादरेण वक्रतुण्डनायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतनं प्रफुल्लवारिजासनं भजामि सिन्धुरासनम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरत्न हे मनूपुर प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रदेन्दुसुन्दरं युगक्षणप्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणीं भजे गजेन्द्ररूपिणम् विरञ्चि विष्णुवन्दितं विरूपलोचनं शुभं गिरीशदर्शनेच्छया समर्पितं पराम्बया निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामुखेष्टकर्मसु स्मृतं भजामि तुन्दिलम् मदौघलग्नचञ्चलालिमञ्जुगुञ्जितारवं प्रलुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् oh mm -hmm.